केषुचन राज्येषु प्रचारकार्येण इतोपि गतिः प्राप्ता। मतदातृवर्गं स्वस्वपक्षे कर्तुं सर्वदलानां नेतारः व्यस्ताः। मध्यप्रदेशे एकचरणात्मकस्य, छत्तीसगढे च द्वितीयचरणात्मकस्य निर्वाचनार्थं स्वप्रत्याशित्वप्रत्यावर्तनस्य अद्य अन्तिमः दिवसः। दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः अद्य मद्यविक्रयणनीतिविषये प्रश्नान् कुर्यात्। प्रवर्तननिदेशालयेन एतस्मिन् विषये विशेषसूचनापुरस्सरं प्रश्नार्थमसौ अद्य आहूतः अस्ति। तृणमूल कांग्रेस सांसदपदासीना महुआ मोइत्रा इत्यसौ अद्य लोकसभायाः नैतिकता समितेः समक्षं स्यात् उपस्थिता। महुआ मोइत्रा इत्यसौ प्रश्नार्थम् उत्कोचग्रहणप्रकरणे अस्ति आरोपिणी। विदेशमन्त्री डॉक्टर एस जयशंकरः पोर्टुगल देशे भारतीय समुदायं सम्बोधितवान्। उक्तवान् च तत्र राजनैतिकसम्बन्धसंवर्धनार्थम् अद्य ततः इटली देशं प्राप्नुयात् विदेशमन्त्री। वित्तमन्त्री निर्मला सीतारमणवर्या श्रीलंका यात्रायाः द्वितीयदिने नाम 200 इत्येतत् सम्मेलनं सम्बोधयेत्। भारत श्रीलंका व्यापार शिखर सम्मेलने अपि असौ भागं गृह्णीयात्। भारतम् अन्ताराष्ट्रीय क्रिकेट परिषदः विश्व चषक प्रतियोगितायाम् अद्य श्रीलंका दलस्य सामुख्यं कुर्यात्। भारतीयं दलम् एतां स्पर्धां विजित्य प्रतियोगितायाः उपान्त्यचक्रे प्रवेष्टुं तत्परः स्यात्। अत्र स्पर्धायां सर्वेषां दृष्टिः विराट कोहली इत्यस्य उपरि स्यात्, यः सचिन तेंदुलकरस्य एकदिवसीय शतकानां विश्वक्रमस्य समीपे अस्ति। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी बांग्लादेशस्य प्रधानमन्त्री पदासीना च शेख हसीना इत्यसौ च भारतस्य साहाय्येन पूरितस्य विकासपरियोजनात्रयस्य दृश्यश्रव्यतन्त्रसाहाय्येन संयुक्तरूपेण उद्घाटनम् अकुरुताम्। तिसृषु आसु परियोजनासु अखौरा अगरतला सीमापारगत रेल सम्पर्कः, खुलना मोगला जलपोताश्रयपरः रेलमार्गः अथ मैत्री इत्याख्यस्य विद्युत् संयन्त्रस्य तृतीयैककं च सम्मिलितानि सन्ति। प्रधानमन्त्री एतस्मिन् अवसरे उक्तवान् यत् गत 9 वर्षेषु आवाभ्यां सम्मिल्य यत् कृतमस्ति तद् गतेषु वर्षदशकेषु न जातमिति। हमारे संबंध निरंतर नई ऊंचाइयां छू रहे हैं। पिछले 9 वर्षों में हमने मिलकर जितना काम किया है, इतना काम कई दशकों में भी नहीं हुआ था। हमने बॉर्डर पर शांति, सुरक्षा और स्थिरता की बहाली के लिए दशकों से लंबित लैंड बाउंड्री एग्रीमेंट किया और मैरीटाइम बाउंड्री को भी सुलझाया। दोनों देशों के लोगों की साझा अपेक्षाओं और आकांक्षाओं पूरा करने के लिए हमने इंफ्रास्ट्रक्चर और कनेक्टिविटी के विकास पर विशेष बल दिया। भारत बांग्लादेशयोः मध्ये तिसृणां विकासपरियोजनानाम् उद्घाटनं बांग्लादेशस्य प्रधानमन्त्रिणा शेख हसीना इत्यनया प्रधानमन्त्रिणा मोदिना च कृतम्। तया उभयोः देशयोः मध्ये दृढं मैत्रीबन्धनं प्रति भारतस्य प्रतिबद्धतायै आभारप्रकटनं कृतम्। I'm extremely happy to join Prime Minister Sri Narendra Modi today to inaugurate 3 projects: Akhaura Agartala Rail Link, Khulna Mongla Port Rail Link Project, and Unit 2 of the Moitri Super Thermal Power Plant Project. The joint inauguration of भारत बांग्लादेशयोः संयुक्तरूपेण 3 विकासपरियोजनानाम् उद्घाटनम् अद्य अभवत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः लद्दाख यात्रायाम् आसीत्। राष्ट्रपतिः लेख इत्यत्र नागरिकाभिनन्दन समारोहे भागग्रहणं कृतवती।
राष्ट्रपतिना उक्तं यत् लद्दाखे पर्यटनक्षेत्रे विकासस्य अपार संभावनाः सन्ति। लद्दाख में वेलनेस टूरिज्म या हेल्थ टूरिज्म के विकास की भी प्रचुर संभावना है। सेवा रिगपा यानी आमची चिकित्सा पद्धति के प्रति लोगों में बड़ी पैमानों पर रुझान दिखाई देता है। आधुनिक चिकित्सा पद्धतियों के साथ साथ ऐसी प्राचीन परंतु वैज्ञानिक चिकित्सा प्रणाली को प्रोत्साहित करना होलिस्टिक हेल्थ केयर के लिए लाभकारी सिद्ध होगा। उपराष्ट्रपतिः जगदीप धनखडः अद्य एकदिवसीय यात्राक्रमे वाराणसीं प्रति गच्छेत्। जगदीप धनखडः तत्र दीनदयाल हस्तकला संकुले आयोज्यमाने 51 राष्ट्रीय समवाय सचिव सम्मेलने मुख्यातिथिरूपेण सम्मिलितः भवेत्। उपराष्ट्रपतिः सम्मेलनमेतत् सम्बोधयेदपि। ततः असौ काशी विश्वनाथ मन्दिरमपि गत्वा पूजार्चनम् अनुष्ठीयात्। भाजपादलस्य केन्द्रीय निर्वाचन समितेः दिल्ल्यां दलस्य केन्द्रीय मुख्यालये उपवेशनं कृतम्। उपवेशने प्रधानमंत्री नरेंद्र मोदी, भाजपादलाध्यक्षः जेपी नड्डा, गृहमन्त्री अमित शाहः, अन्ये च निर्वाचन समिति सदस्याः च भागग्रहणं कृतवन्तः। उपवेशने राजस्थान तेलंगाना राज्ययोः अवशिष्टासनेषु प्रत्याशिनां नाम्नां विचारः अभवत्। भाजपादलं तेलंगाना राज्याय अधुना यावत् आहत्य 53 नाम्नां घोषणां कृतवत्। तत्रैव राजस्थाने अधुना यावत् 24,100 प्रत्याशिनां घोषणा भाजपादलेन कृता। दिल्ल्याः मद्यनीति धनशोधन प्रकरणस्य अन्वीक्षणाय मुख्यमंत्री अरविंद केजरीवालः प्रवर्तननिदेशालयेन आहूतः। अद्य अस्मिन् प्रकरणे प्रवर्तननिदेशालयः प्रश्नान् पृच्छेत्। प्रवर्तननिदेशालयेन उक्तं यत् अस्मिन् प्रकरणे 38,300 कोटिरूप्यकाणां धनशोधनस्य साक्ष्याणि सन्ति। प्रवर्तननिदेशालयात् पूर्वम् अस्मिन् वर्षे एव केन्द्रीयान्वीक्षणाभिकरणेन केजरीवालः पृष्ठप्रश्नः। आम आदमी पार्टी इति दलस्य नेता मनीष सिसोदिया, संजय सिंह च अस्मिन् प्रकरणे प्रवर्तननिदेशालयेन पूर्वमेव निगडितः। राज्यसभायाः समक्षं विशेषाधिकार हनन सम्बद्धानां समेषामपि लम्बितप्रकरणानां समीक्षायै सदनस्य विशेषाधिकार समितेः उपवेशनं श्वः अर्थात् नवम्बर मासस्य 3 दिनाङ्के अनुष्ठितं स्यात्। सूत्रानुसारं समिति समीपे विद्यमानानां सर्वेषां प्रकरणानाम् एव समीक्षा एतस्मिन् सत्रे समीक्षा सम्भवेत्। ध्यानास्पदमस्ति यत् आपदलीययोः सांसदयोः राघव चड्ढा, संजय सिंह इत्येतयोः अथ तृणमूल कांग्रेस दलस्य सांसदस्य डेरेक ओब्रायन इत्येतस्य च प्रकरणानि समिति समीपे सन्ति। राघव चड्ढा प्रकरणे तावत् उच्चतमन्यायालयस्य साम्प्रतिकटिप्पणीम् आधृत्य सदनस्य विशेषाधिकारसमितेः एतदुपवेशनं विशिष्टं महत्वास्पदं च आमन्यमानमस्ति। संसदि प्रश्नार्थम् उत्कोचग्रहण प्रकरणे तृणमूल कांग्रेस दलस्य सांसदपदासीना महुआ मोइत्रा इत्यसौ अद्य लोकसभायाः नैतिकता समितेः समक्षम् उपस्थिता भवेत्। इतः प्राक् महुआ मोइत्रा प्रकरणस्य अन्वीक्षणं कुर्वतीं समितिं प्रति एव प्रश्नान् उत्थापितवती। असौ कथितवती यत् नैतिकता समितिः कथितस्य अपराधस्य आरोपाणाम् अन्वीक्षणपरम् अधिकारं न दत्ते इति। तावदसौ समिति समीपे उपस्थित्यां सत्यां समिति समुत्थापितान् एकैकप्रश्नानाम् उत्तरं दातुं सिद्धा इति अवदत्। मोइत्रा एकस्मिन् सामाजिक अन्तर्जालपटले अलिखत् यत् नैतिकता समितिः कथितानाम् आरोपाणाम् अन्वीक्षणाय समुचितः मञ्चः नास्ति इति। तावत् एतस्मिन् प्रकरणे परिदेवकः निशिकान्त दुबे इत्यसौ ग्वालियर नगरे सः उक्तवान् यत् महुआ मोइत्रा इत्येतस्याः समितिसमक्षमम् उपस्थितिः विनिर्धारिता एव, अतः साम्प्रतं किमपि कथनम् अनर्गलं स्यादिति। विदेशमन्त्री डॉक्टर एस जयशंकरः पोर्टुगल देशे भारतीय समुदायं सम्बोधितवान्। कार्यक्रमे पोर्टुगल देशस्य विदेशमन्त्री जोआओ ट्राविन्हो इत्यसौ अपि सम्मिलितः अभवत्। डॉक्टर एस जयशंकरः भारत यूरोपीय संघस्य सम्बन्धवर्धने पोर्टुगल देशस्य योगदानं चर्चितवान्। सः उक्तवान् यत् अस्मिन् दिशि पोर्टो शिखरसम्मेलनं महत्त्वपूर्णमासीत्।
डॉक्टर जयशंकरः वैश्विककार्यस्थले प्रवासनस्य गतिसंवर्धनस्य अथ सहभागितायाः च प्रासङ्गिकतां चर्चितवान्। सः पोर्टुगल देशे भारतीयजनेभ्यः भारत-पोर्टुगल राजनयिकसम्बन्धानां 50-वर्षपूर्तिसमारोहे सहयोगाय आह्वानं कृतवान्। वित्तमन्त्रीपदासीना निर्मला सीतारमणवर्यायाः श्रीलङ्कायात्रायाः अद्य द्वितीयं दिनमस्ति। निर्मला सीतारमण अद्य श्रीलङ्कादेशे भारतीयमूलतमिलजनानाम् आगमनस्य 200-वर्षपूर्त्यवसरे आयोज्यमाने कार्यक्रमे भागं गृह्णीयात्। तत्र श्रीलङ्काप्रशासनेन आयोजितं नाम 200 इत्याख्यं सम्मेलनं च असौ सम्बोधयेत्। समारोहे श्रीलङ्कादेशस्य राष्ट्रपतिः रनिल विक्रमसिंघे इत्यसौ प्रधानमन्त्री दिनेश गुणावर्धने इत्यसौ अपि च सम्मिलितौ स्याताम्। कोलम्बो नगरं प्राप्य तावत् निर्मला सीतारमणवर्या श्रीदलाडा मालिगावा इत्यत्र पूजां समाचरितवती। असौ अनुराधापुरा इत्यत्र श्रीमहाबोधिस्थले अपि श्रद्धाञ्जलिम् अर्पितवती। स्वीययात्रावधौ असौ महत्त्वपूर्णवाणिज्यिकवार्तासु राजनयिकविमर्शेषु अपि तत्र श्रीलङ्कादेशे सम्मिलिता जायेत। भारत-संयुक्त अरब अमीरात देशं च अन्तरा वर्तमानं शिक्षासहयोगम् अधिकं सुदृढं कर्तुम् एकस्मिन् ज्ञापनपत्रे हस्ताक्षरं जातम्। अस्मिन् अवसरे केन्द्रीयशिक्षामन्त्री धर्मेन्द्रप्रधानः उक्तवान् यत् संयुक्तारब अमीरात देशः वैश्विकं प्रमुखं आर्थिकं नगररूपम् इव अथ भारतं वैश्विकस्तरे प्रतिभाश्रयणभूतमिति। एतत् ज्ञापनपत्रं भारत-संयुक्तारब-अमीरातयोः मध्ये वैश्विकावसरेभ्यः पारस्परिकसमृद्धिभ्यः च विद्यमानशक्तिपुञ्जस्य उपयोगं कर्तुं सामर्थ्यम् इतोपि उद्भावयेत् इति। केन्द्रीयशिक्षामन्त्री अवदत् यत् एतत् ज्ञापनपत्रं द्वयोः देशयोः उच्चशिक्षणसंस्थानां शैक्षिकानुसन्धानसहयोगसन्दर्भे अपि मार्गं प्रशस्तं कुर्यात् अथ देशद्वयगतसाहमत्येन एतेन कौशलक्षमतासंवर्धनस्य सौविध्यमपि संवर्धेत् इति। देशे अधुना हैकिंग इति उपकरणगतम् अनधिकृतप्रवेशप्रकरणं चर्चायामस्ति। राहुल गान्धिं समेत्य बहवः नेतारः आरोपितवन्तः यत् तेषां दूरभाषयन्त्रे अनधिकृतप्रयासः क्रियमाणः अस्ति इति प्रतिभाति। भाजपादलनेता रविशङ्करप्रसादः तावत् एतस्मिन् प्रकरणे उक्तवान् यत् अत्र दूरभाषयन्त्रगतप्रकरणे एप्पल समवायः स्पष्टीकरणं दद्यात्। तेन उक्तं यत् एप्पल इत्येतेन समवायेन स्वयमेव उक्तं यत् एषा सूचना अस्माभिः 50-100 देशेषु ख्यापिता आसीत् इति। भारतम् अन्ताराष्ट्रिय क्रिकेट् परिषदः विश्वचषकप्रतियोगितायाम् अद्य श्रीलङ्कादलस्य सामुख्यं कुर्यात्। भारतीयं दलम् एतां स्पर्धां विजित्य प्रतियोगितायाः उपान्त्यचक्रे प्रवेष्टुं तत्परं स्यात्। अत्र स्पर्धायां सर्वेषां दृष्टिः विराट् कोहली इत्यस्य उपरि स्यात्, यः सचिन तेन्दुलकरस्य एकदिवसीयशतकानां विश्वविक्रमस्य समीपे अस्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।